तन्मात्रं तिष्ठ। ननसखी मम समय नास्ति सत्वरं गन्तुमिच्छामि। तव किमर्थं कीदृशी त्वरा? मम विद्यालये वार्षिकोत्सवः अस्ति। तत्र नाटकं, गीतं, नृत्यं, भाषणम् इत्यादि कार्यक्रमाः सन्ति। भवती वार्षिकोत्सव किं करोति? अहं समूहगायनं करोमि। मम सखी नृत्य करोति, बालके अभिनयनाट्ये कुर्वन्ति। साधु साधु को आगच्छति तत्र? डॉक्टर सीमा रवींद्र देशपांडे वर्य विदर्भ बुनियादी उच्च विद्यालय जूनियर महाविद्यालय स्वरूपेण प्राचार्यरूपेण सन्ति। आचार्य पदवी आङ्ग्लसाहित्य विषयेन इति तस्या संशोधनविषय आसीत् कंपैरेटिव स्टडी ऑफ कॉमन मॅन इन द वर्क्स ऑफ आर के नारायण आर के लक्ष्मण इति। सत्यं खलु के सन्ति ते? राष्ट्रीय स्तरे खो खो तथा एथलेटिक्स इत्यादि क्रीडापटुः आसीत्। कथालेखनं, नाट्यलेखनं, कवितालेखनं च इति तस्याः विशेषरुचिः अस्ति। सा श्री चैतन्य भारती फाउंडेशन तस्याः संस्थाः अध्यक्षापिका अस्ति। स्त्रियांना समाजबोधाय परिवारेषु प्रबोधनाय लेखना दिग्दर्शनम् अभिनयश्च क्रियते। अनादिमे अनन्तमे इति स्वतन्त्रवीर सावरकरं जीवनाधारं नाटकं सः 45 महिला इति सः प्रस्तुतम्। कृष्णाय इति अशीतिः नाटक महिलाभिः सह प्रस्तुतिः आगामिनि वर्षे सरदार वल्लभभाई पटेल जीवनाधारिष्ठ नाटक स्थापयिष्यति। सकुटुम्बकं तथा कार्यक्रम इति नाम्ना आसीत्। साधु साधु सखियतम् अहमपि चलामि त्वया सह। धन्यवादः।